हरि ओम षण्णो मित्रशं वरुणः षण्णो भवत्वर्यमा षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायु त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि हृदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतो तत्वक्तारमवतो अवतु माम् अवतु वक्तारम् ओम शांति शांति शांतिः शीक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तस्यैक्षाध्यायः सह नौ यशः सह नौ ब्रह्मवर्चसम् अदादस्सगुं हिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मं तामहासगुं हिता इत्यासक्ष्यते अतादिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् इत्यदिलोकम् अदादिज्यौतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यदिज्यौतिषम् अदादिविद्यम् आचार्यपूर्वरूपम् अन्तेवाक्स्युत्तररूपं विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यदिविद्यम् आदादिप्रजं मातापूर्वरूपं पितोत्तररूपं प्रजासन्धिः प्रजननगुं सन्धानम् इत्यदिप्रजम् अदाध्यात्मम् अतरा अणुपूर्वरूपम् उत्तरा अणुरुत्तररूपं वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति मामासगुं हिता एवमेतामहासगुं हिता व्याख्याता वेता सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन स्वर्गेण लोकेन यश्चन्दसा वृषभो विश्वरूपः छन्दोभ्योऽद्यमृतात् सम्बभूव समेन्द्रो मेतया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमर्तमा कर्णाभ्याम्बोरिविश्रुवं ब्रह्मणः कोशोषि मेतया पीतः सुदं मे गोवाया आवहन्ति वितन्वाना कुर्वाणा क्षीरमात्मनः वासागुं शिवमहावश्च अन्नपाने च सर्वथा ततो मे श्रियमावह लोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा तमायन्तु ब्रह्मचारिणः स्वाहा समायन्तु ब्रह्मचारिणः स्वाहा यशोजने सानि स्वाहा श्रेयान्वस्य सोसानि स्वाहा तं त्वाभगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रलाखे निबहं तुयि मृजे स्वाहा
यदा वप्रवसायन्ति यतामासा अहचरम् एवं मां ब्रह्मचारिणः दातरायन्तु सर्वदा स्वाहा प्रतिवेशोऽसि प्रमावाहि प्रमापद्यस्व भूर्भुवस्सुवरिदिवा एवात्तिस्रोऽव्याकृतयः तासामुहस्मै तां चतुर्थीं माहाशमस्य प्रवेशयते मह इति तद्ब्रह्म स आत्मा अङ्गान्यन्या देवता भूरिति वा अयं लोकः भुवरित्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरिति वा रुचः भुव इति सामानि सुवरिति यजोगुंसि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा येदा सदस्रो व्याकृतयः तायो वेद स वेद ब्रह्म सर्वेस्मै देवा मलिवा वहन्ति क्षय एदोऽन्दरहृदय आकाशः तस्मिन् अयं पुरुषो मनोमयः अमृतो हिरण्मयः अंतरे न तालुके येषस्तन इव वलम्पते क्षेन्द्रयोनिः यत्र सौखे शान्तो विवर्तते व्यपोक्य शीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिं वाक्पतिः चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मं प्राणामनानन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यौर्दिशो वान्दरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मं प्राणो व्यानो पान उदानः समानः चक्षुश्रोत्रं मनो वाक्त्वक् सर्ममागुं सग्गस्नावाद्दिमज्जा एतदधिविधाय ऋषिरदोषत् पां त्वं वा इदगुं सर्वं पां ते नैव पां तग् स्पृणोतीति ओमिति ब्रह्म ओमिदीदगुं सर्वं ओमित्येदनुग्रति अस्म वा अभ्यो श्रावयेद्य श्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि सगुंशन्ति ओमित्यत्पर्युं प्रतिगृहं प्रतिगृह्णाति ओमिति ब्रह्मा प्रचोदि ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाः ब्रह्मोपाप्नवानेति ब्रह्मैवोपाप्नोति हृदं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अदितयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च
प्रजाश्च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजादिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवतारातीतरः तप इति तपो नित्यः पौरुसृष्टिः स्वाध्याय प्रवचने ये वेति नाको मौत्कल्यः तद्दिदभः अगं वृक्षस्य रेरिव कीर्तिपृष्टं गिरेरिव ऊर्ध्वपवित्रो वाजिनीमृतमस्मि त्रिविनगुं सुवर्चसं सुमेधा अमृतोषिता इदिद्विषङ्गोर्वेदानुमचनं वेदमनोच्चार्यार्योन्वान् शास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमद आचार्याय प्रियन्दनमारुध्य प्रजादन्तुं मा व्यवशेषि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं बोध्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्मस्माकुं कुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्सर्मश्रेयागुंसो ब्राह्मणा तेषां त्वयासनेन प्रसदितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं रिया देयं प्रिया देयं संविदा देयम् अदयदिदे कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणा संवर्षिणः युक्ता अयुक्ताः अलोक्सा धर्मकामाश्यो यथा ते तेषु वर्तेरन् तथा ते अदाभ्यादेशो ये तत्र ब्राह्मणाः संवर्षिणः युक्ता अयुक्ताः अलोक्सा धर्मकामाश्यो यथा ते तेषु वर्तेरन् तथा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषद् षडनुशासनम् एवमुपासितव्यम् एवमुचैतदुभाष्यम् षण्णो मित्रशं वरुणः षण्णो भवद्वर्यमा षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं हृदमवादिशं सत्यमवादिशं तन्मामावीर तद्वक्तारमावीर आवीर्माम् आवीर्वक्तारम् ओम शांति शांति शांतिः सहनाववदो सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 ब्रह्मविदाप्नोति परं तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपच्यतेति तस्मात् बाह्ये तस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अदभ्यपृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स
वा एष पुरुषोन्नरसमयः तस्यमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजायन्ते याकाश्च पृथिवी गुंसृता अतो अन्नेनैव जीवन्ति अतैनत्तपियं यन्तः अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति येनं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्तन्ते अद्यदेते च भूतानि तस्मादन्नं तदुच्यते इति तस्मात् वा एतस्मान्नरसमयात् अन्योन्नरात्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य प्राण एव शिरः व्यानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्या पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वौषधमुच्यते सर्वमेव आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते इति तस्यैष एव शारीर आत्मा यत्पूर्वस्य तस्मात् वा एतस्मान् प्राणमयात् अन्योन्दरात्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य यजुरेव शिरः ऋग्दक्षिणपक्षः सामोत्तरपक्षः आदेश आत्मा अदर्वाङ्गिरसपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदासनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मान्मनोमयात् अन्योन्दरात्मा ज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः हृदं दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा महबुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेद तस्मान् से प्रमोच्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुते इति तस्यैष एव शारीर आत्मा यत्पूर्वस्य तस्मात् वा एतस्मात् विज्ञानमयात् अन्योन्दरात्मा आनन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणपक्षः प्रमोदो उत्तरपक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेदसेत् अस्ति ब्रह्मेति वेदसेत् सन्नमेनं ततो विदिरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अदोऽनुप्रश्ना उता विद्वानमुं लोकं प्रेत्य कच्छन गच्छति
आहो विद्वानमुं लोकपेत्य कच्चित् समश्नुता ऊ सोगामयत बहुश्याम प्रजायेति सदबोधप्यद सदवस्तप्वा इदं सर्वमसृजत इदं किञ्च तद्दृष्ट्वा तदेवानुप्राविशते तदनुप्रविश्य सत्यञ्च चाभवते निरुक्तञ्च निरुक्तञ्च निरयनञ्च निरयनञ्च विज्ञानञ्च विज्ञानञ्च सत्यञ्च सत्यमभवते इदं किञ्च तत्सत्यमित्यासक्ष्यते तदप्येष श्लोको भवति असन्वायिदमग्र आसीत् ततो वै सदायत तदा मानवं सदवमसिजत तस्मात् तत्सत्कृतमुच्यत इति यद्वै तत्स्मुकृतं रसो वै सः रसगुङ्केवाग्लाप्नो भवति केयवान् प्राणयात् याते आकाश आनन्दो न स्यात् ये शक्यायनन्ति यतोऽक्यवैषये तस्मिन् निरुक्तेनात्मीये निलेने भयं प्रतिष्ठा विन्तते अदसो भयङ्गो भवति यतोऽक्यवैषये तस्मिन् मन्तरं कुरुते अद तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति भवति भीषोदते सूर्यः भीषात्मादग्निश्चेन्द्रस्य मृत्युर्धा भवति पञ्चमैति शैशावानन्दस्य मीमागुंसा भवति युवा स्यात् साधुयुवाध्यायकः आशिष्टो दृष्टो बलिष्ठः तस्येयं पृथिवी सर्वविद्यास्पूर्णा स्यात् स एको मानुष आनन्दः ते ये सदं मनुष्यानन्दः स एको मनुष्यगन्धर्वामानन्दः सोऽस्त्रियस्य सागामगतस्य ते ये सदं मनुष्यगन्धर्वामानन्दः स एको देवगन्धर्वानानन्दः सोऽस्त्रियस्य सागामगतस्य ते ये सदं देवगन्धर्वामानन्दः स एकं पितॄणां शरीरलोकानामानन्दः सोऽस्त्रियस्य साकामगतस्य ते ये सदं पितॄणां शरीरलोकानामानन्दः स एकजानां देवानामानन्दः सोऽस्त्रियस्य साकामगतस्य ते ये सदमानञ्च देवानामानन्दः स एककर्मा देवानामानन्दः ये कर्मणा देवानामपीयन्ति सोऽस्त्रियस्य साकामगतस्य ते ये सदं कर्म देवानामानन्दः स एको देवानामानन्दः सोऽस्त्रियस्य साकामगतस्य ते ये सदं देवानामानन्दः स एक इन्द्रस्यानन्दः सोऽस्त्रियस्य साकामगतस्य ते ये सदमिन्द्रस्यानन्दः स एको बृहस्पतेरानन्दः सोऽस्त्रियस्य साकामगतस्य ते ये सदं बृहस्पतेरानन्दः स एको प्रजापतेरानन्दः सोऽस्त्रियस्य साकामगतस्य ते ये सदं प्रजापतेरानन्दः स एको ब्रह्मणानन्दः सोऽस्त्रियस्य साकामगतस्य यश्चायं पुरुषे यश्चासावादित्ये स एकः स एवं विद् अस्माल्लोकात् प्रेत्य एदमन्नमयमात्मानमुपसङ्ग्रामति एदं प्राणमयमात्मानमुपसङ्ग्रामति एदं मनोमयमात्मानमुपसङ्ग्रामति एदं विज्ञानमयमात्मानमुपसङ्ग्रामति एदमानन्दमात्मामुपसङ्ग्रामति तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसातः आनन्दं ब्रह्मणो विद्वान् नभिगेदि गदासनेति एदगुंसाभवति किमगुंसाद् नागवरं किमगुं पापमकरमिति एवं विद्वान् आत्मा स्मृतुते उपेयुक्तेयविषेतमाना एवं वेद इत्युपनिषत् उद्दीप्य जातवेदोपक्तं निरुदति मम वसुगुष्यमज्ञमावहै अनञ्च दुषो दुषः विद्यास्वाभ्यै नमसोपसत्यात्मिकं देवं मित्रं देयन्नारुतो राधाभिषा वर्तयन्तः जय विजय बाबा
தோன்றின பெருமாள் அன்று ஞானமளந்த பெருமாள் பறையாறு சடையானும் நான்முகனும் இந்திரனும் ஏத்த நின்ன பெருமாள் அது தன்னை அன்றாய் எனக்கு அளித்த பெருமாள் ஆண்டாளி குழல் முடித்த பெருமாள் அஞ்சலி என்னை அஞ்சலலை அஞ்சல் என்று அழைப்பும் பெருமாள் ஆசாடி முடியேந்தி காதல் செய்தானவன் ஊர்நாசமாக வல்ல நம்பிய பெருமாள் ஓடி வந்த வேவையார் ஒரு தலையாய் தாடகையை கொன்று வந்த கலாரவா கண் உறவத்தனை உதத்தவனால் உண்டான விடாதீரவோ மாளும் பார்மாளும் புகழ்ந்து புகழ்ந்து போக மயக்காரவா திருவஞ்சனம் கண்டால் அடியோ மாடன் நாடும் பிரேண்ணி ஆயிரம் பல்லாண்டு வந்திருவான மொழியாமரைய வண்ணரைய துன்பமிக பெயரால் அயர் ஒன்றில்லா சுகம் வளர கொண்டார் வாழ்ந்திடுக வாழ்ந்திடுகவே. ஹரி ஓம் சஹஸ்ரசீர்ஷா புருஷः சஹஸ்ராட்ச சஹஸ்ரபாத் தபோமின் விஸ்வதோ விருத்வா அத்யதிஷ்டத்ததாங்குலம் புருஷ ஏவேதகும் சர்வம் யத்பூதம் யச்ச பவ்யம் உதாம்ரத்வசேஷானः यदन्नेनाधिरोहति वेदावानस्य महिमा अधोऽध्यायामिश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्वहृदय पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं व्यक्रामदे साधनानतने हवि तस्मात् विराडजायत विराजो अधिपुरुषः सजातो अत्यर्चत पश्चात् भूमिमतो पुरः यत्पुरुषेण अभिषाः एव यज्ञमदन्वत वसन्तो अस्यासीतार्ज्यं भीष्मयुद्मः शरद्दभिः सप्तास्यासन् परितयः सप्तसमितकृता देवा यज्ञं तन्मानाः अपतन् पुरुषं भुजं सम्यग्यं वर्षिलिब्रौसन् पुरुषं जातमकृता तेन देवायजन्त साध्यार्षयचये तस्मात् यज्ञात् सर्वौदा संवृतं वृषराज्यं पशोगुष्ठागुश्चक्रे वायव्यान् आरण्या ग्राम्याजय तस्मात् यज्ञात् सर्वौदा सुरसामानि जग्निरे सन्दागुं जग्निरे तस्मात् तस्मादजायत तस्मादज्वा जायन्त एकेशो मया ददा पावोगजग्निरे तस्मात् जावय यत्पुरुषं व्यदतो कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहू कावूरूपादौ उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यकृतः ऊरू तदस्येद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुहादिन्द्रस्याग्निश्च प्राणाद् वायुरजायत नाभ्यासीदन्तरिक्षं शीष्णोद्यौ समवर्तत पद्भ्यां भूमिनिर्दशोऽस्त्राट् तदा लोकागुम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विवदन्यदास्ते दादा पुरस्ताद्यमुदा जगार चक्रप्रविद्वान् प्रतिदशदस्रः त्वमेवं विद्वान् अमृतैव भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देवनागं महिमानसृजन्ते यत्र पूर्वे साध्या सन्ति देवाः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तदादि तस्य त्विष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमायानुमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान् अमृतैव भवति नान्यपन्था विद्यते यनाय प्रजापतिः शरदि गर्भे अन्तः
अजायमानो बहुधा विजायते तस्य तीनामरिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसा यो देवेभ्यादपदी यो देवानां पुरोहिता पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्म्यं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्वान् तस्य वेदा असन्वसे रीचते लक्ष्मी च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनीषाणाम् अमं मनीषाणां सर्वं मनीषाणाम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् धनुर्धराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् ॐ धनुर्धराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् दूर्वसि दूर्वदूर्वन्दं दूर्वदयोऽस्मान् दूर्वदिदं वयं दूर्वा देवानामसि उद्दीप्य जातवेदोपग्नं निरदति मम शोकुष्यमज्ञमावहि जीवन